श्रीमन्नारायणीयं पदवदशकं सृष्टिभेदवर्णनमु वैकुंठवद्धितबलोथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथा तिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधांसृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् मनसा सनकं सनन्दं भूय सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमद्यतो जनिमृडो भवदेकदेशः नामानि मे कुरुपदानि च हविरिञ्चेति आदौ रुरोद किल तेन च विभिन्नरूपम् रुद्रं विधाय दयिता वनिताश्च दत्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घ सम्पूर्यमाण भुवनत्रयभीतचेताः मा प्रजाः सृजतपश्चरमङ्गलायेति आचष्टतं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलहाः पुलस्त्यः अङ्गादजायतभृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन्भवदङ्क्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणीं विधाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैस्सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्नि जानन् गणाश्चतुरानोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् आप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य श्रीपुंसभावमभजन्मनु तद्वधूभ्याम् अभ्यां च मानुपकुलानि विवर्धयस्त्वं गोविन्दमारुतपुराधिपरुन्धिरोगान् सृष्टिभेदवर्णनमु अनुपदवदशकमु समाप्तं नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द